इयम् आकाशवाणी दिल्ली केन्द्रमस्ति। संस्कृतसौरभस्यान्तर्गतम् अद्य भेटवार्तायाः विषयः वर्तते संस्कृतस्य नवीनः शब्दकोशः। संवादाय अद्य अस्मत्समक्षं राजते राष्ट्रिय शैक्षिक अनुसन्धान प्रशिक्षण परिषदि शिक्षा एवं भाषा विभागे प्राक्तनः अध्यक्षः संस्कृतगुणगणगरिष्ठः साहित्यस्य मर्मज्ञ विद्वान् प्रोफेसर केसी त्रिपाठीवर्यः। तेन सह भेटवार्ता करोति शिक्षा सेमवालः। महोदय, सर्वविदितं यत् संस्कृते बहवः पुरातनशब्दकोशाः सन्ति, यथा अमरकोशः, आप्टे विरचितः शब्दकोशः, मोनियर् विलियम्स् विरचितः शब्दकोशः। वयं जानीमः यत् भवान् अपि नूतनशब्दकोशस्य विनिर्माणे सम्बद्धः संलग्नः च अस्ति। अस्य वैशिष्ट्यं कृपया अस्मान् बोधयतु। धन्यवाद शिक्षा। संस्कृत शब्दकोशः निरन्तरं वर्धमानं भवति, यतोहि समये समये नूतनशब्दाः आयान्ति। साम्प्रतं यथा मशीन् युगं वर्तते, बहवः शब्दाः समागताः ये खलु पूर्वे नासन्। यथा इंटरनेट एवमेव टेलिफोन, वाईफाई इत्यादयः बहवः शब्दाः सन्ति ये खलु पूर्वे नासन्, किन्तु साम्प्रतं तेषाम् आवश्यकता अस्ति। एवं प्रकारेण नूतन आगतानां शब्दानां कृते संस्कृतेऽपि शब्दाः भवन्तु इति वयं संस्कृत अध्यापकाः चिन्तयन् सर्वदा प्रयत्नं कुर्मः। ये खलु शब्दकोशाः यथोक्तं तत्र भवति मोनियर् विलियम्, आप्टे शिवराम बामन आप्टे महोदयेन विरचितम्, अन्यच्च अमरकोशः, वाचस्पत्यं, शब्दकल्पद्रुम इत्यादयः ये कोशाः सन्ति ते तु बृहत्तमाः भवन्ति। छात्राणां कृते ये खलु झटिति एव ज्ञातुम् इच्छन्ति तेषां कृते लघु लघु शब्दकोशानाम् अपि निर्माणं चलति। NCERT पक्षतः कोशद्वयं, प्रथमं तु बाल संस्कृत शब्दकोश, अनन्तरं विद्यार्थी संस्कृत साहित्य संदर्भकोश। तो बाल संस्कृत शब्दकोशस्य निर्माणं कथं? यथा पृष्टं यत् कोशास्तु सन्ति, नूतन शब्दकोशानां निर्माणस्य का आवश्यकता? एवमेव भवति, यतोहि ते तु बृहत्तमाः सन्ति। लघुकोशः बालानां कृते अपेक्षितं भवति, अथवा यथोक्तम् आधुनिके काले बहवः नूतन शब्दाः समाजे समागताः। तेषां शब्दानां संस्कृते संयोजनं सम्यक् भवेत्। मन्ये शक्तिग्रहं व्याकरणोपमानात् कोशाप्तवाक्यात् व्यवहारतश्च। वयं कथं निर्णेतुं शक्नुमः यत् अयं शब्दः साधु असाधु वा? तत्र कः प्रमाणः? तो व्याकरणं प्रमाणं। कदाचित् व्याकरणद्वारा अपि सम्यक् न भवति। यथा एकम् उदाहरणं करोमि। शशाङ्कः चन्द्रस्य कृते प्रसिद्धः अस्ति, शशाङ्कः। एवमेव मृगाङ्कः अपि चन्द्रस्य कृते अस्ति। शशः अस्ति अस्य इति शशि इत्यपि वर्तते चन्द्रस्य कृते। व्याकरणेन जातं, व्याकरणेन एतदपि जातं यत् मृगः अस्ति अस्य इति मृगी, किन्तु मृगी शब्दस्य लोके अन्यः अर्थः वर्तते। स एव शब्दः अग्रे गन्तुं शक्नोति, कोशे आनेतुं शक्यते, येन यस्य लोके प्रभावः। अब NCERT पक्षतः कोशद्वयं, बाल संस्कृत शब्दकोश, यतोहि लघु लघु बालाः भवन्ति। षष्ठी कक्षायां, पंचम कक्षायां, चतुर्थ कक्षायां एवमेव द्वादश कक्षा पर्यन्तं विद्यालयी शिक्षा अन्तर्गते। तेषां कृते तु वाचस्पत्यं समीचीनं नास्ति। बालः तत्रैव ज्ञातुम् इच्छति यत् इंटरनेट अहं जानामि, अस्य कृते संस्कृते कः शब्दः वर्तते, अथवा समाचारपत्रं, न्यूज़ पेपर इत्यस्य कृते अपि शब्दः भवेत्। समाजस्य एवं प्रकारिकीम् आवश्यकताम् अनुभूय संस्कृतज्ञैः संस्कृतस्य शब्दकोशस्य निर्माणे प्रवृत्तिः जाता। नवीनशब्दानां संस्कृते समाहरणे कीदृशं काठिन्यं भवता अनुभूतं? संस्कृतसमुन्नयनाय कथं च तेषां निवारणं कर्तुं शक्यते? यतोहि झटिति एव नूतनानां शब्दानां कृते संस्कृतस्य शब्दस्य प्राप्तिः न भवति। उद्योगः करणीयः।
यथा एतस्य कृते समाचारपत्रं यतोहि लोके समाचार इति चलति, एवमेव वार्तापत्रं संस्कृते वार्ता शब्दस्य बहवो अर्थाः। महाभारते का च वार्ता किमाश्चर्यं कः पन्था कश्च मोदत वार्ता। भवती पृष्टवती यत् कथं वयं निराकरणं कुर्मः। यथा संवाददाता, आकाशवाणी पक्षतः संवाददाता शब्दस्य संस्कृते कः अर्थः भवेत्? तो वार्ताहरः इति निर्मितम् आकाशवाणी विद्वद्भिः साम्प्रतं चलति, किन्तु अन्यत्र वार्ता शब्दस्य अन्यः अर्थः। तो शब्दानाम् अनेकार्थः। अस्मात् कारणात् एव संस्कृते या भाषायां श्लेषालङ्कारोऽपि भवति, यमकालङ्कारोऽपि भवति। एकः शब्दः भिन्ने भिन्ने अर्थे अपि प्रयुज्यते, किन्तु लोके यथा व्यवहारं भवेत्, लोकः यथा स्वीकरोति तथैव अस्माभिः संस्कृतस्य शब्दस्य निराकरणं क्रियते। किन्तु अन्यच्च एकः शब्दः अस्ति अधुनैव कृतं, जादुई पिटारा। एनसीईआरटी द्वारा निर्मितम् अस्ति जादुई पिटारा। संस्कृते एवं न भवति, किन्तु तत्रोक्तं यत् जादुई पिटारा इत्यस्य कृते संस्कृतस्य शब्दः अपि अन्वेष्य। ऐन्द्रजालिकः पिटकं पेटिका मंजूषा वा बहु भीषणः शब्दः भवति ऐन्द्रजालिकः। लघु लघु बालानां कृते ऐन्द्रजालिकः इति शब्दस्य प्रयोगः भीषणतमः भवति। अनन्तरं चिन्तितं किं भवेत्, सरलम् अथवा निकटः यः भवेत् जादुई पिटारा श्रवण माध्यमेन यथा। तदा प्रोफेसर राजेंद्र मिश्र, अभिराज राजेंद्र मिश्रैः चर्चा कृता। तैः उक्तम् अस्य शब्दस्य प्रयोगः अन्य माध्यमेन पूर्वमेव कृते। कथं? जातुधानः। तो ये खलु जातुधानाः भवन्ति ते मायाविनः भवन्ति, समये समये रूपपरिवर्तनं कुर्वन्ति। जादुई ततः एव आगतम् अयं शब्दः, जातु स्वीकृतम्। अस्माभिः तत्र जातुपिटकम् इति कृतं। जातुपिटकं श्रवणेनापि जादुई पिटारा इति शब्दस्य निकटे तथैव ध्वनिः आयाति। तो एवं क्रमेण अत्र जादुई पिटारा इत्यस्य कृते जातुपिटकम् इति निर्धारितम्। नवीन शब्दकोशस्य निर्माण प्रक्रियायां कीदृशानां विषय विशेषज्ञानां सहकारिता वर्तते, तेषां योगदानं कथं महत्त्वपूर्णम् अस्ति? सम्यक्। नवीन शब्दकोशः न केवल एनसीईआरटी संस्थायां निर्मीयते, आयोगः वर्तते, कोशस्य आयोगः वर्तते। किं नाम सम्यक् नाम स्मरामि, किन्तु कश्चन आयोगः वर्तते। तेन वैज्ञानिक शब्दकोश इति माध्यमेन बहूनां शब्दानां, मन्ये वैज्ञानिक शब्दानां, भौगोलिक शब्दानां, ऐतिहासिक शब्दानां, अन्ये च ये खलु गणित शब्दानां, समाजशास्त्रीय शब्दानां तत्र चयनं कृतं। विशेषज्ञास्तु संस्कृतस्य एव भवन्ति, किन्तु समाजशास्त्रीयाः, भूगोलविषयिकाः, विज्ञानविषयिकाः अपि अध्यापकाः तत्र भवन्ति। तेषां सहयोगेन वयं तत्र संस्कृतस्य शब्दस्य रचनां कुर्मः। यथा संभवं यदि संस्कृते कुत्रचित् प्रयुक्तः आसीत् तस्य स्वीकृतिः, अन्यथा तेन यन्निकटं भवति तस्य तत्र स्वीकारः क्रियते। तत्र तस्मिन् कोश निर्माणे सन्ति आचार्याः बलदेवानन्दसागराः, डॉक्टर वेदप्रकाश मिश्र महाभागाः, अन्ये च प्रोफेसर रमेश पांडे महाभागाः, कमला भारद्वाज महोदया, एवमेव अन्येपि विद्वांसः तत्र सन्ति। ते तत्र आगत्य कार्यं कुर्वन्ति। एवं प्रकारेण विदुषां सहयोगः स्वीक्रियते, येन माध्यमेन वयं नूतन संस्कृतस्य निर्माणं, नूतन संस्कृत शब्दानां निर्माणं, प्रयोगः च अस्माभिः क्रियते। एकः अन्यः अपि श्लोकः, एकः अन्यः अपि कोशः निर्मीयते। पुणे इत्यत्र अस्ति प्रायोगिक शब्दकोशः वर्तते। कथं? प्रायोगिकः शब्दकोशः। ओम, यथा कश्चन शब्दः अस्ति, सः शब्दः कुत्र कुत्र कतिवारम् आगतः, तत्सर्वं तत्र निर्देशः क्रियते। अधुना अपि साम्प्रतं यथा शीतलकं, पूर्वं तु नासीत्, किन्तु शीतलकम्, अन्यच्च वर्तते इंटरनेट, अन्तर्जालम्।
एवमेव शिक्षाविभागे अवबोधः टेलिफोन् इत्यस्य कृते दूरभाषः कथं जातं दूरभाषा दूरे वार्ता यथा भवति तस्मात् कारणात् दूरभाषा चाय भवतु नाम चायपानं किन्तु उष्णपेयमपि भवति एतस्य कृते कंप्यूटर् सङ्गणकः सर्वे कुर्वन्ति किम् एवं संस्कृते विशेषता अस्ति यत् शब्दस्य विनियोगः कथं भवेत् तत्र भवती जानन्ति यत् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् आरती हेतौ अयं श्लोकः पठ्यते अर्थः तु किमपि पृथक् एव किन्तु कर्पूरशब्दः तत्र आगतः कर्पूरस्य आरती इत्यस्य कृते कर्पूरगौरं करुणा पूर्वमेव उक्तं मया समाजे लोके यथा भवति स्वीकृतिः तथैव शब्दस्य साधुता भवति पाणिनिमहोदयेन बहूनां शब्दानां रचना शिक्षिता अन्ते कथितं यत् उणादयोः बहुलम् अन्येषामपि शब्दानां निर्माणं कर्तुं शक्यते यतोहि लोके नीर जलस्य कृते कति शब्दाः बहवः शब्दाः सन्ति स्थाने स्थाने देशे देशे प्रान्ते प्रान्ते सर्वत्र नीर शब्दस्य बहवः प्रयोगः जलं नीरं तोयम् अम्बु इत्यादि एवं प्रकारेण यथा लोके चलति लोके यथा स्वीकृतिः भवति तथैव शब्दस्य साधुता भवति एवं प्रकारेण ये खलु विद्वांसः भवन्ति ते तत्र आगत्य अन्यासां भाषायाम् अपि ये शब्दाः समागताः किन्तु संस्कृतस्य निकटे सन्ति तेषाम् अपि तत्र संयोजनं क्रियते अस्तु महोदय वयं ज्ञातुम् इच्छामः यत् भवता मते नवीनसंस्कृतशब्दकोशस्य माध्यमेन कथं संस्कृतस्य आधुनिकीकरणं कर्तुं शक्यते वा कथम् आधुनिकसमये भाषायाः सशक्तीकरणं कर्तुं शक्यते नवीनशब्दकोशे केवलं नवीनशब्दानां कोशः नैव भवितुं शक्यते यतोहि कोशः वर्तते कोशः इति पदस्यापि अनेके अर्थाः सन्ति मधुकोशः धनकोशः रत्नकोशः अथवा अन्नमयकोशः मनोमयकोशः प्राणमयकोशः एवमेव अस्ति किन्तु कोशस्तु पूर्णरूपेण एव निर्मीयते केवलं नूतनानाम् एव शब्दानां तत्र समाहारः यदि क्रियते तर्हि सम्यक् कोशः नैव भवितुं शक्यते अथवा नूतनशब्दानाम् अपि तत्र संयोगः क्रियते संस्कृतभारती माध्यमेन अपि आकाशवाणी पक्षतः अपि लघुकोशः कोशस्य निर्माणः जातः अधुना वयं ज्ञातुमिच्छामः यत् नूतनशब्दानां कृते संस्कृते सम्यक् रूपेण निर्माणप्रक्रियायां गुणवत्तायाः निर्धारणं कथं भवति शोभनं बहु शोभनं पृष्टं गुणवत् यतोहि कस्यापि शब्दस्य कृते कस्यापि शब्दः यदि स्वीक्रियते केवलं शब्दस्य कृते शब्दः तर्हि गुणवत्तायाः हानिः भवितुं शक्यते अतः शब्दस्य कृते यः शब्दः निर्धार्यते तस्य तत्र ये भवन्ति विद्वांसः ते सर्वे विचारं कुर्वन् सम्यक् विचार्य एव शब्दस्य निर्धारणं क्रियते यतोहि यदि कोऽपि कथयति यत् नवीनः शब्दः मन्ये किमस्ति मल्टी लेवल बिल्डिंग अस्य कृते कथं शब्दं भवेत् तो एतस्य कृते बहुभूमिक भवनम् इति चर्चा द्वारा निर्धारितं वर्तते बहुभूमिक भवनं नूतनानाम् आधुनिकानां शब्दानां समाजे यथा अन्यासु भाषासु विशेषतः आङ्ग्लभाषायां ये नूतनशब्दाः समागताः तेषां कृते अपि संस्कृते नूतनशब्दानां रचना सम्यक् रूपेण क्रियते प्रयोगदृष्ट्या अपि साधुता तत्र चिन्त्यते बहुशः धन्यवादः महोदय संस्कृतसौरभस्यान्तर्गतं भवन्तः श्रुतवन्तः भेटवार्ता विषयः आसीत् संस्कृतस्य नवीनः शब्दकोशः संवादाय अस्मत्समक्षम् आसीत् प्रोफेसर केसी त्रिपाठीवर्यः तेन सह आसीत् डॉक्टर शिक्षा सेमवालः अनेन सह कार्यक्रमोऽयं सम्पन्नः भवति नमो नमः।